ॐ श्री गणेशाय नमः। अथ श्री पंचमुखी हनुमत् हृदय विनियोगः। ॐ अस्य श्री पंचवक्त्र हनुमत् हृदय स्तोत्र मन्त्रस्य भगवान् श्री रामचंद्र ऋषिः, अनुष्टुप् छन्दः, श्री पंचवक्त्र हनुमान देवता, ॐ बीजं रुद्रमूर्तये इति शक्तिः, स्वाहा कीलकं, श्री पंचवक्त्र हनुमद्देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानं। ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह सीता सन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरं भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इंद्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता संतोषकारण समुद्रोल्लंघन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्य मुखे क्षण सर्वदेवासु संसेव्य मुनिसंघ नमस्कृता अर्जुनध्वज संवास कृष्णार्जुन सुपूजिता धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान् आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपावनचर ऋष्यमूककृतालय धान्यमालेशापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह सीता सन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो। महास्थित नमो नमः। कलाकाष्ठस्वरूपाय मास संवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरं भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इंद्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता संतोषकारण समुद्रोल्लंघन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्य मुखेक्षण सर्वदेवासु संसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान् आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसंभव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमालेशापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह सीता संतोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय मास संवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरं भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इंद्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता संतोषकारण समुद्रोल्लंघन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्य मुखेक्षण सर्वदेवासु संसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान् आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त। वासुदेव नमोऽस्तु ते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपावनचर ऋष्यमूक कृतालय धान्यमालेशापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः। हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इंद्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता संतोषकारण समुद्रोल्लंघन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण सर्वदेवासु संसेव्य मुनिसंघ नमस्कृता अर्जुनध्वज संवास कृष्णार्जुन सुपूजिता धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान् आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपावनचर ऋष्यमूक कृतालय धान्यमालेशापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः। हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय। राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह सीता सन्तोषकर्ण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरं भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण। सर्वदेवासु संसेव्य मुनिसङ्घ नमस्कृत। अर्जुनध्वज संवास कृष्णार्जुन सुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान् आहतासुरनायक। भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमालेशापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः। हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह सीता सन्तोषकर्ण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरं भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण। सर्वदेवासु संसेव्य मुनिसङ्घ नमस्कृत। अर्जुनध्वज संवास कृष्णार्जुन सुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान् आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसंभव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमालेशापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता संतोषकारण समुद्रोल्लङ्घन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण सर्वदेवासु संसेव्य मुनिसङ्घ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थकाममोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान् आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसंभव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमालेशापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापः सीता सन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इंद्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता संतोषकारण समुद्रोल्लंघन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्य मुखेक्षण सर्वदेवासु संसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान् आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसंभव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमालेशापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापः सीता सन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इंद्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण समुद्रोल्लंघन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं। दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वर सौम्य मुखे क्षण। सर्वदेवासु संसेव्य मुनिसंघ नमस्कृता। अर्जुन ध्वज संवास कृष्णार्जुन सुपूजिता। धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक। ब्रह्मास्त्रवन्द्य भगवान आहतासुरनायक। भक्तकल्प महाभुज भूतबेतालनाशक। दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव। नमः पंपा वनचर ऋष्यमूक कृतालय। धान्यमालेशापहर कालनेमी निबर्हण। सुवर्चला प्राणनाथ रामचंद्र परायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं शयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः। हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकर्ण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक। नमो कैलासनिलय मलयाचल संश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनूद्भव। नमः सुग्रीव सचिव सीता संतोषकारण। समुद्रोल्लङ्घन नमो सौमित्री प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वर सौम्य मुखे क्षण। सर्वदेवासु संसेव्य मुनिसंघ नमस्कृता। अर्जुन ध्वज संवास कृष्णार्जुन सुपूजिता। धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक। ब्रह्मास्त्रवन्द्य भगवान आहतासुरनायक। भक्तकल्प महाभुज भूतबेतालनाशक। दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव। नमः पंपा वनचर ऋष्यमूक कृतालय। धान्यमालेशापहर कालनेमी निबर्हण। सुवर्चला प्राणनाथ रामचंद्र परायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं शयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः। हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह। सीता सन्तोषकर्ण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरं भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इंद्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता संतोषकारण। समुद्रोल्लंघन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्य मुखेक्षण। सर्वदेवासु संसेव्य मुनिसंघ नमस्कृत। अर्जुनध्वज संवास कृष्णार्जुन सुपूजित। धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक। ब्रह्मास्त्रवन्द्य भगवान् आहतासुरनायक। भक्तकल्प महाभुज भूतबेतालनाशक। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसंभव नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमालेशापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः। हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह। सीता सन्तोषकर्ण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरं भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इंद्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता संतोष कारण समुद्रोल्लंघन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः छायाग्रह हर नमो वरसौम्य मुखे क्षण सर्वदेवासु संसेव्य मुनिसंघ नमस्कृत अर्जुन ध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपा वनचर ऋष्यमूक कृतालय धान्यमालेशापहर कालनेमी निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापह सीता सन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इंद्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता संतोष कारण समुद्रोल्लंघन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः छायाग्रह हर नमो वरसौम्य मुखे क्षण सर्वदेवासु संसेव्य मुनिसंघ नमस्कृत अर्जुन ध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपा वनचर ऋष्यमूक कृतालय धान्यमालेशापहर कालनेमी निबर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः। हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकर्ण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचल संश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनूद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्री प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण। सर्वदेवासु संसेव्य मुनिसङ्घ नमस्कृत। अर्जुनध्वज संवास कृष्णार्जुन सुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्रवन्द्य भगवान् आहतासुरनायक। भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमालेशापहर कालनेमि निबर्हण सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पदकरं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं शयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनुः सुमङ्गलः। हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्।